श्रीगणेशाय नमः। श्रीलक्ष्मीकवचम् विनियोगः। ॐ अस्य श्री लक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता, अनुष्टुप् छन्दः, श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः, नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी, रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरी, विशालाक्षी योगमाया कौमारी चक्रिणी तथा, जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा, हरिप्रिया हरिरामा जयङ्करी महोदरी, कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी, जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे, सुखदा मोक्षदा देवी चित्रकूटनिवासिनी, भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः, त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र, धनार्थे लभते धनं, मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं, वन्ध्या च गर्भिणी भवेत्, धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत्, मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यति, सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने, राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम्, अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यते। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं, शृणुयाद्य शुद्धबुद्ध्या द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते, मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः, लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्, शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी, कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी, वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी, विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी। कुलदेवे नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि मूढतां हर मे देवी त्राहि मां शरणागताम्। क्षमस्व भगवन्त्यव क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादि परिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत् सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवे त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवे त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णा प्रिया त्वं भाण्डीरे चन्द्रां चन्दनकानने विरजा चम्पकवने सतशृङ्गे च सुन्दरे। पद्मावती पद्मवने मालते मालते वने कुन्ददन्ते कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्ब काननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवताः सर्वा मुनयो मनवस्तथा रुरुदुर्नर्मवदनः शुष्ककण्ठोष्ठतालुकः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वे लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यां मते सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं। परमैश्वर्ययुक्तं च। विद्यावन्तं यशस्विनं। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रेर्लभते श्रियाम्। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वत् धर्ममोक्षसुहृत्प्रदम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरी। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी। जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत्। मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी। कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे। देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि मूढतां हर मे देवी त्राहि मां शरणागताम्। क्षमस्व भगवन्त्यव क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत् सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवे त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवे त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णा प्रिया त्वं भाण्डीरे चन्द्रां चन्दनकानने विरजा चम्पकवने सतशृङ्गे च सुन्दरे। पद्मावती पद्मवने मालते मालते वने कुन्ददन्ते कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्ब काननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवताः सर्वा मुनयो मनवस्तथा रुरुदुर्नर्मवदनः शुष्ककण्ठोष्ठतालुकः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वे लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यां मते सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं। परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रेर्लभते श्रियम्। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वत् धर्ममोक्षसुहृत्प्रदम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरी। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी। जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत्। मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं। शृणुयाद्य शुद्धबुद्ध्या द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी। कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी। विश्ववन्द्यां महाघोरां। त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि मूढतां हर मे देवी त्राहि मां शरणागताम्। क्षमस्व भगवन्त्यव क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादि परिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवे त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवे त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णा प्रिया त्वं भाण्डीरे चन्द्रां चन्दनकानने विरजा चम्पकवने सतशृङ्गे च सुन्दरे। पद्मावती पद्मवने मालते मालते वने कुन्ददन्ते कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्ब काननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवताः सर्वा मुनयो मनवस्तथा रुरुदुर्नर्मवदनः शुष्ककण्ठोष्ठतालुकः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वे लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यां। मते सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियाम् हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवाम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वत् धर्ममोक्षसुहृत्प्रदम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यति सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यते। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हे कुलस्वामिनी। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे। भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी। कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत्। तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने। प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते। जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि। मूढतां हर मे देवी त्राहि मां शरणागताम्। क्षमस्व भगवन्त्यव क्षमाशीले परात्परे। शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत् सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। रासेश्वर्यधिदेवे त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवे त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णा प्रिया त्वं भाण्डीरे चन्द्रां चन्दनकानने। विरजा चम्पकवने सतशृङ्गे च सुन्दरे। पद्मावती पद्मवने मालते मालते वने। कुन्ददन्ते कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्ब काननेऽपि च। राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवताः सर्वा मुनयो मनवस्तथा। रुरुदुर्नर्मवदनः शुष्ककण्ठोष्ठतालुकः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं। यः पठेत् प्रातरुत्थाय स वै सर्वे लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यां मते सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियाम् हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवाम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वत् धर्ममोक्षसुहृत्प्रदम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यति सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यते। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्यात् द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि मूढतां हर मे देवी त्राहि मां शरणागताम्। क्षमस्व भगवन्त्यव क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत् सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवे त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवे त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णा प्रिया त्वं भाण्डीरे चन्द्रां चन्दनकानने विरजा चम्पकवने सतशृङ्गे च सुन्दरे। पद्मावती पद्मवने मालते मालते वने कुन्ददन्ते कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्ब काननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवताः सर्वा मुनयो मनवस्तथा रुरुदुर्नर्मवदनः शुष्ककण्ठोष्ठतालुकः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवः कृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वे लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यां मते सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियाम्। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वत् धर्ममोक्षसुहृत्प्रदम्।